संपूर्णानंद संस्कृत विश्वविद्यालये अधुना कबड्डी क्रीडा प्रतियोगिता प्रचलति। मन्ये इदानीं क्रीडां कुर्वन्तः क्रीडकाः सन्नद्धाः सन्ति। क्रीडारेखाभ्यन्तरे अद्य संपूर्णानंद संस्कृत विश्वविद्यालये कबड्डी प्रतियोगिता आरभ्यते। अस्माकं क्षेत्रं सज्जमस्ति, छात्राश्च सज्जाः वर्तन्ते। अत्र 6 गणाः भागं ग्रहीष्यन्ति। सर्वेपि गणाः शिक्षिताः, तेषां कबड्डी प्रतियोगितायाः नियमाः तैः अवगताः सन्ति। एवं सर्वापि सज्जता सिद्धा अस्ति। वयम् इदानीं क्रीडाम् आरभामः। संचालक महोदयाः क्रीडा संचालयितुं क्रीडा प्रांगणं प्रति गच्छन्तः सन्ति। चंद्रमौली ट्रस्ट वेद विद्यालयतः अपि क्रीडकाः समागताः सन्ति। संपूर्णानंद संस्कृत विश्वविद्यालये भारतीय ज्ञान परंपरा प्रकोष्ठस्योपक्रम रूपेण इयं कबड्डी क्रीडा प्रतियोगिता समायोज्यते। अस्यां क्रीडायां के नियमाः भवन्ति, कथं क्रीडा करणीया इति सर्वम् अभिलक्ष्य क्रीडा संचालकेन अत्र निर्देशः दास्यते। यतोहि कश्चन नियमभङ्गः करोति सः निरस्तः भविष्यति, सः बहिर्गमिष्यति इति सर्वान् उपदिशन्ति। अधुना कः समूहः प्रथमं क्रीडां करिष्यति अस्य निर्णयः सञ्जातः। स्वामी नारायणानंद तीर्थ वेद विद्यालयेन निर्णयः स्वपक्षे कृतः। सः स्वकीयं क्रीडकं प्रेषयति। अधुना पुनः अयं क्रीडकः सम्यक् रूपेण क्रीडित्वा स्वकीयं पक्षं गतः। पुनश्च अपरेण समूहेन एकः क्रीडकः समागच्छति चीटिकावादनेन। पुनश्च अस्याः क्रीडायाः समारम्भो सञ्जातः। दुर्गाप्रसादः सम्यक् रूपेण क्रीडां प्रदर्शयति। अतीव उत्साहः विद्यते, यतोहि सम्यक् रूपेण क्रीडां कुर्वन्तः अयं क्रीडकः स्वकीयां बलं प्रदर्शयति। उत्साहं वर्धयन्तः अपि ये दर्शकाः सन्ति तत्र सम्यक्। पुनश्च स्वामीनारायणानन्द तीर्थवेदविद्यालयतः यः समूहः समागतः अस्ति ततः एकः क्रीडकः गतः अस्ति। सम्यक् रूपेण सः गत्वा पुनः प्रत्यावर्तित। सम्यक् रूपेण अयं क्रीडकः क्रीडां करोति भो। सम्यक् रूपेण कार्यं शोभनम्, अतीव शोभनं कार्यं कृतवान् सः। उभयोः पक्षयोः सम्यक् रूपेण निर्णयः कृतः संचालकेन। सम्यक् रूपेण क्रीडां प्रदर्शयति अयं क्रीडकः। स्वकीयां भागं सम्यक् रूपेण गृहीत्वा समागच्छति। पुनः एकवारं वेदांती वेद विद्यापीठ समूहेन गतः यः क्रीडकः अस्ति सम्यक् रूपेण क्रीडां क्रीडितवान्। पुनश्च अयं क्रीडकः सम्यक् रूपेण क्रीडां वेदांती वेद विद्यापीठ समूहः अधुना समृद्धः दृश्यते। अस्य क्रीडकस्य ग्रहणाय उद्यतः यत् अहं विजयी भवामि इति कृत्वा सः सम्यक् रूपेण क्रीडां प्रदर्शयति। पुनश्च वेदांती वेद विद्यापीठपक्षतः यः समूहः समागतः अस्ति। अधुना विजेता कः भविष्यति अस्य कृते उभयोः समूहयोः केवल 5 क्रीडकाः एव भविष्यन्ति इति निर्देशः क्रीडा संचालकेन प्रदत्तः। तर्हि समूहमध्ये चर्चा भवति कः 5 भविष्यति इति। 5 मध्ये एकस्मिन् समूहे क्रीडकाः भविष्यन्ति। तर्हि के क्रीडकाः भविष्यन्ति इति निर्णयः मन्ये सञ्जातः। 5 तस्मिन् समूहे, 5 अस्मिन् समूहे इदानीं सन्नद्धाः सन्ति। अस्यां क्रीडायां कः विजेता भविष्यति, कः समूहः विजेता भविष्यति अस्य कृते सम्यक् रूपेण वेदांती वेद
विद्यापीठतः यः समूहः समागतः अस्ति तत्र द्वौ क्रीडकौ निरस्तौ सञ्जातौ वेदान्ती विद्यापीठसमूहेन अत्र नारायणानन्दतीर्थविद्यालयसमूहस्य उभौ क्रीडकौ निरस्तौ कृतौ पुनश्च नारायणानन्दतीर्थविद्यालयसमूहस्य एकः क्रीडकः क्रीडनाय गतः अङ्कं ग्रहीतुं सः गतवान् अस्ति क्रीडासञ्चालकेन। अधुना यः विजेता समूहः अस्ति तस्य यः पराजितः समूहः अस्ति तस्य परस्परं मेलनं भवेत् अस्य कृते निर्देशः प्रदत्तः। सर्वेपि क्रीडकाः परस्परं सौहार्दभावेन मेलनं कुर्वन्ति। विश्वेश्वरवेदभवनसमूहः सम्पूर्णानन्दसंस्कृतविश्वविद्यालयसमूहः क्रीडयितुं क्रीडाप्राङ्गणे समुपस्थितौ भवतः एकतः सम्पूर्णानन्दसंस्कृतविश्वविद्यालयः एकतः विश्वेश्वरवेदभवनं समूहः इदानीं समागतः अस्ति। तयोर्मध्ये निर्णयः भविष्यति यः कः समूहः प्रथमं प्रहारं करिष्यति। प्रहाराय निर्णयः अधुना क्रीडासञ्चालकेन विधास्यते। पुनः सम्पूर्णानन्दसंस्कृतविश्वविद्यालयसमूहः विश्वेश्वरवेदभवनसमूहः क्रीडनाय समूहे समुपस्थितः अस्ति। क्रीडायाः यः नियमः अस्ति एतयोः समूहयोः कृतेपि क्रीडासञ्चालकेन क्रीडायाः नियमः निर्दिश्यते। क्रीडासञ्चालकः क्रीडानियमान् निर्दिशति। यदि कश्चन क्रीडकः नियमभङ्गं करोति सः निरस्तः भविष्यति। तस्य निरस्तीकरणं भविष्यति। सः बहिर्गत्वा एकत्र स्थाने उपविशति इति सर्वं निर्देशः विधास्यते क्रीडासञ्चालकेन। तत्र आचार्यवर्येण निर्णयः क्रियते कः समूहः प्रथमं प्रहारं करिष्यति। अधुना विश्वेश्वरवेदभवनसमूहः प्रहाराय विजितः। पुनः विश्वेश्वरवेदभवनसमूहेन यः क्रीडकः क्रीडां करणाय गतः सः सम्यक् रूपेण क्रीडां प्रदर्श्य स्वकीये समूहे प्रत्यावर्तितः। तत्र मन्ये एकः क्रीडकः निरस्तीकृतः। पुनः चन्द्रमौळिवेदविद्यालयसमूहः यः अस्ति ततः एकः क्रीडकः आगत्य क्रीडां करोति। सम्यक् रूपेण क्रीडां प्रदर्श्य सः प्रत्यावर्तितः। मन्ये उभौ समूहौ क्रीडायाः कृते सन्नद्धौ भवतः सम्यक् रूपेण क्रीडां करोति। अधुना स्वामी विश्वेश्वरवेदभवनविद्यालयः समूहः यः आगतः अस्ति तत्र लघुबालकाः अपि सम्यक् प्रदर्शनं कुर्वन्ति मन्ये पश्यामः। पुनश्च चन्द्रमौळिवेदविद्यालयसमूहः यः अस्ति ततः एकः क्रीडकः पुनः आगतः अस्ति। क्रीडकेषु मध्ये उत्साहः एतावान् उत्साहः अस्माभिः अवलोक्यते। अतीव आनन्दप्रदः अयं आनन्दप्रदः अयम् अवसरः। यदा अस्मिन् अवसरे इयं क्रीडा क्रीड्यते तत्र मन्ये अतीव सम्यक् रूपेण क्रीडां कुर्वन्ति। उत्साहसम्पन्नाः क्रीडकाः क्रीडां कुर्वन्ति। यत्र विश्वेश्वरवेदभवनतः समागताः क्रीडकाः सम्यक् प्रदर्शनं कुर्वन्ति। सर्वेपि क्रीडकाः सम्यक् रूपेण क्रीडां प्रदर्शयन्ति। सम्यक् रूपेण ते क्रीडां प्रदर्शयन्ति। मन्ये सोऽपि क्रीडकः निरस्तीकृतः। शोभनं पुनः क्रीडकेषु मध्ये सम्यक् रूपेण क्रीडा भवति। एतयोर्मध्ये या क्रीडा भवति इयं क्रीडा अतीव हर्षप्रदा विद्यते। इमां क्रीडां दृष्ट्वैव मे चेतः मोमुद्यते। सम्यक् रूपेण ते ग्रहणं कुर्वन्ति। अत्र पश्यामः लघुबालकाः एतावत् सामर्थ्यं स्वकीयं सामर्थ्यं प्रदर्शयन्ति। मन्ये कथं ते बुद्धेः बलस्य च प्रयोगं कुर्वन्ति। अत्र पुनश्च चन्द्रमौळिवेदविद्यालयसमूहस्य एकः क्रीडकः क्रीडनाय समागतः स्वकीयां सामर्थ्यं प्रदर्श्य प्रत्यावर्तितः। अस्मिन् समूहे उभावपि क्रीडकौ अवशिष्टौ स्तः। तथा च विश्वेश्वरवेदभवनसमूहे मन्ये क्रीडकानां संख्या अधिका विद्यते। पुनश्च एकः लघुबालकः आगत्य क्रीडां करोति सम्यक् रूपेण। पुनश्च
एकेन क्रीडकेन पुनः स्वकीयः प्रयासः अनुष्ठितः अस्ति। पश्यामः किं करिष्यति। सम्यक् रूपेण सः क्रीडां प्रदर्श्य समागतः चन्द्रमौली वेद विद्यालयसमूहेन एकेन एव अवशिष्टेन क्रीडकेन पुनः गतः। पुनः क्रीडासञ्चालकेन निर्णयः कृतः यत् सम्पूर्णानन्द संस्कृतविश्वविद्यालयसमूहः इदानीं पराजितः। विश्वेश्वरवेदभवनं समूहः इदानीं विजितः। क्रीडकेषु मध्ये सम्यक् उत्साहः अवलोक्यते। कः समूहः विजेता भविष्यति अस्य कृते उभावपि समूहौ सन्नद्धौ भवतः। पुनश्च विश्वेश्वरवेदभवनतः यः समूहः समागतः अस्ति सः समूहः क्रीडनाय गतः अस्ति। पुनः क्रीडकाः सन्नद्धाः सन्ति ग्रहणाय। पश्यामः अयं क्रीडकः गृहीतः भविष्यति न वा मन्ये गृहीतः न पुनः प्रत्यावर्तितः स्वकीये समूहे। पुनश्च सम्पूर्णानन्द संस्कृत विश्वविद्यालयतः यः समूहः अस्ति सः पुनः गतः अस्ति क्रीडनाय। सर्वेपि क्रीडकाः इति यदि धैर्यं न भविष्यति तर्हि क्रीडायां सम्यक् रूपेण सः विजित्य समागतः। एकः क्रीडकः इतोपि निरस्तीकृतः। पुनश्च सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य यः समूहः अस्ति तस्य समूहस्य एकः क्रीडकः तत्र स्वकीयं बलं प्रदर्शयितुं क्रीडायां गतः अस्ति। सम्यक् रूपेण बलं प्रदर्श्य प्रत्यावर्तितः। सम्यक् रूपेण अयं लघुबालकः स्वकीयां बलं प्रदर्श्य प्रत्यावर्तितः। अस्यां क्रीडायां बहु आनन्दः समायाति। आनन्दप्रदः इयं क्रीडा विद्यते। पुनः एकवारं क्रीडां कर्तुं यः क्रीडकः समागतः स्वकीयां क्रीडां सम्यक् रूपेण क्रीडयति। सम्यक् रूपेण सः बहिर्गतः अयं क्रीडकः। पुनश्च एकवारं क्रीडकेषु मध्ये उत्साहः अवलोक्यते अस्माभिः। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य यः समूहः समागतः अस्ति सः स्वकीयां बलं प्रदर्शयितुम् इदानीम् अपरस्मिन् समूहे गतः। क्रीडकेषु मध्ये एतावान् यः उत्साहः अवलोक्यते अस्माभिः सः अतीव आनन्दप्रदः मोदप्रदः विद्यते। अनया क्रीडया मन्ये समाजे लोके यः उत्साहः प्रसरति तश्च एकेन क्रीडकेन सम्यक् रूपेण क्रीडां कर्तुम् अपरस्मिन् समूहे गतः। स्वकीयां क्रीडां सम्यक् रूपेण क्रीडित्वा सः प्रत्यावर्तितः। एकः प्रियांशु नामकः यः क्रीडकः अस्ति सः सम्यक् रूपेण क्रीडां करोति। क्रीडायां स्वकीयं प्रदर्शनं सम्यक् रूपेण करोति। सः क्रीडां क्रीडित्वा पुनः स्वकीये समूहे प्रत्यावर्तितः। पुनश्च विश्वेश्वरवेदभवनतः यः क्रीडकः समागतः अस्ति सः क्रीडकः अपि सम्यक् रूपेण गत्वा अतिरिक्तान् अङ्कान् विजित्य समागतः। पुनश्च सम्यक् रूपेण गृहीतः क्रीडकः। क्रीडकेषु मध्ये द्वन्द्वक्रीडकैः अयं क्रीडकः गृहीतः। सर्वेपि सञ्चालकाः आचार्याः क्रीडकाः छात्राः दर्शकाः सर्वेपि मोदमानाः अवलोक्यन्ते। सर्वत्र इतस्ततः उपविश्य स्वकीयाम् उपस्थितिं सम्यक् रूपेण प्रदर्शयन्ति मन्ये। पुनश्च एकः क्रीडकः ध्वनिमाध्यमेन अपरस्य क्रीडकस्य उत्साहं न्यूनीकरोति। पुनः कबड्डी कबड्डी इति उक्त्वा अयं क्रीडकः क्रीडायां प्रविष्टः। मन्ये एतावत् आर्द्रा भूमिः अस्ति तत्रापि स्थित्वा एते क्रीडकाः क्रीडां कुर्वन्ति इति महद् आश्चर्यस्य विषयः। धैर्येण क्रीडां कुर्वन्तु इति निर्देशः कृतः। सम्यक् रूपेण क्रीडां क्रीडित्वा अयं क्रीडकः स्वकीयां प्रदर्शनं करोति सम्यक् रूपेण। सम्यक् रूपेण विश्वेश्वरवेदविद्यालयसमूहः प्रदर्शनं विधाय स्वकीयां क्रीडां प्रदर्शितवन्तः। अधुना कः समूहः प्रथमं क्रीडिष्यति अस्य कृते आचार्य
वर्यैः प्रोफेसर् दिनेश कुमार गर्ग महोदयैः इदानीं निर्णयः कृतः। वेदविद्यानिधि पाठशाला समूहः यः अस्ति तस्य समूहस्य अयं क्रीडकः क्रीडां प्रदर्शयति। क्रीडाप्रदर्शने सम्यक् रूपेण सः समागतः, परञ्च कश्चन नियमभङ्गः सञ्जातः, येन नियमभङ्गकारणेन सः निरस्तः सञ्जातः। इयं क्रीडा अतीव आनन्दप्रदा क्रीडकानां कृते विद्यते। तत्र निर्णायकाः सम्यक् रूपेण सन्नद्धाः सन्ति। अयं क्रीडकः सम्यक् रूपेण क्रीडकैः गृहीतः, अङ्के उत्थाय सः क्रीडां गृहीतवन्तः। अपरः क्रीडकः गतस्तु, परञ्च क्रीडकैः तत्र गृहीत्वा उत्थाय निरस्तीकृतः। सर्वैरपि क्रीडकैः, आचार्यैः, निर्णायकैः सम्यक् रूपेण सम्पन्नैः इयं क्रीडा समायोज्यते। पुनश्च चन्द्रमौली विद्यालयसमूहतः यः समूहः गतः सः वेदविद्यानिधि समूहस्य क्रीडकां निरस्तीकृत्य प्रत्यावर्तितः। पुनश्च एकः क्रीडकः चन्द्रमौली विद्यालयसमूहं प्रति गत्वा अतिरिक्तान् अङ्कान् अर्जित्य पुनः विजित्य समागतः। पुनश्च वेदविद्यानिधि समूहः यः समागतः अस्ति, तथा यः क्रीडकः गतः सम्यक् रूपेण क्रीडकैः गृहीतः अस्ति। सामान्ये सम्यक् रूपेण क्रीडा प्रचलति, क्रीडकाः सोत्साहसम्पन्नाः सन्ति। ततश्च पुनः एकः क्रीडकः समागतः वेदविद्यानिधितः, सः सम्यक् रूपेण गत्वा स्वकीयं क्रीडकम् इदानीम् एकं क्रीडकम् इतोपि गृहीतवान् अस्ति। पुनः अत्र 4 क्रीडकाः वेदविद्यानिधिसमूहे क्रीडन्ति। चन्द्रमौली वेदविद्यालयतः यः समूहः समागतः अस्ति, सः इदानीं समृद्धः अवलोक्यते। तत्र क्रीडकानां संख्या अधिका विद्यते। पुनश्च वेदविद्यानिधि विद्यालयसमूहतः यः क्रीडकः अस्ति, सः गत्वा स्वकीयं बलं बुद्धिं च प्रदर्श्य प्रत्यावर्तितः। पुनः वेदविद्यानिधितः यः क्रीडकः समागतः सम्यक् रूपेण क्रीडां प्रदर्शयति। क्रीडां प्रदर्श्य स्वकीये समूहे समागतः क्रीडां पश्यन्ति। पृष्ठेपि क्रीडकाः, दर्शकाः उत्थाय सम्यक् रूपेण क्रीडां कुर्वन्ति। अत्रापि एकः क्रीडकः रेखाम् अतिरिच्य बहिर्गतः, अतः सोऽपि निरस्तः सञ्जातः। तथा च परस्परं तथापि अनेन क्रीडकेन स्वकीयं प्रदर्शनं तु विहितं, परञ्च क्रीडकैः सम्यक् रूपेण अयं क्रीडकः गृहीतः। भारतीयज्ञानपरम्परा प्रकोष्ठस्य उपक्रमः कबड्डी क्रीडा प्रतियोगिता सम्पूर्णानन्द संस्कृतविश्वविद्यालयस्य दीक्षान्तमण्डपम् इति स्थानके इदानीं समायोज्यते। अतीव आनन्दप्रदा इयं क्रीडा। अस्यां क्रीडायाम् अतीव आनन्दः समायाति। क्रीडकाः सोत्साहसम्पन्नाः विद्यन्ते। अस्मिन् विश्वविद्यालये एतादृशी क्रीडा समायोज्यते। पुनश्च उभावपि क्रीडकौ इदानीं निरस्तौ सञ्जातौ। अस्यां क्रीडायां विश्वविद्यालयस्य महनीयाः आचार्याः, विद्वांसः, निर्णायकाः, सञ्चालकाः सर्वेपि समुपस्थाय क्रीडायाः आनन्दं गृह्णन्ति। प्रथमचक्रम् इदानीं समाप्तं। सर्वेपि सकृत् क्रीडितवन्तः। तत्र 3 विजेताः गणाः वर्तन्ते। तेषाम् इतोपि अग्रे चक्रं चलिष्यति। तदनन्तरं वयं समापनचक्रे गमिष्यामः। सम्पूर्णानन्द संस्कृतविश्वविद्यालयस्य यः समूहः अस्ति सः, तथा च नारायणानन्दतीर्थवेदविद्यालयस्य यः समूहः अस्ति, पुनश्च एकवारं क्रीडनाय समुद्यतः। अत्र सम्यक् रूपेण क्रीडकेषु मध्ये क्रीडा प्रचलति। विश्वविद्यालयस्य
इयं या प्रतियोगिता अस्ति सा प्रतियोगिता अतीव आनन्दप्रदा अस्ति। अस्यां क्रीडायाम् अतीव आनन्दः समायाति। अतिरिक्तम् अङ्कम् अर्जित्य अयं क्रीडकः गतः। क्रीडायां भागं ग्रहीतुं सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य कुलसचिवमहोदयाः अधुना क्रीडायां समागताः सन्ति। एतादृशी या क्रीडा अस्ति सा क्रीडा अतीव प्राचीना क्रीडा अस्ति। अस्यां क्रीडायां बलस्यापि बुद्धेरपि आवश्यकता भवति। सम्यक् रूपेण क्रीडकैः अयं क्रीडकः गृहीतः। सम्पूर्णानन्द संस्कृत विश्वविद्यालय समूहतः या क्रीडकः क्रीडति सः स्वकीयं प्रयासं कृतवान्, परञ्च सम्यक् रूपेण क्रीडकैः अयं क्रीडकः गृहीतः। नारायणानन्द तीर्थवेद विद्या समूहतः या क्रीडकः समागतः अस्ति, सोऽपि क्रीडकैः गृहीतः, निरस्तः सञ्जातः सम्यक् रूपेण। सर्वे अपि क्रीडकाः, सर्वेपि आचार्याः, सर्वेपि छात्राः, सर्वेपि दर्शकाः, गुरवः, आचार्याः, प्रशासनिकाः अत्र विश्वविद्यालये क्रीडायां भागं गृहीतवन्तः। एतादृशी क्रीडा यदि कुत्रापि अवलोक्यते तत्र महान् आनन्दः समायाति। सम्यक् रूपेण अयं क्रीडकः क्रीडति भो स्वकीयं विना रेखाम् अस्पर्शैव सः प्रत्यावर्तितः। पुनश्च सम्पूर्णानन्द संस्कृत विश्वविद्यालय समूहतः अयं क्रीडकः क्रीडां क्रीडयितुं समागतः। स्वकीयां क्रीडां सम्यक् रूपेण प्रदर्श्य प्रत्यावर्तितः। पुनश्च अत्र नारायणानन्द तीर्थवेद विद्यालय समूहतः या क्रीडकः समागतः सः सम्यक् रूपेण क्रीडति। स्वकीयां रेखां संस्पर्श्य सः प्रत्यावर्तितः। पुनश्च सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य क्रीडकः क्रीडां क्रीडयित्वा पुनः स्वकीये समूहे प्रत्यावर्तितः। अधुना नारायणानन्द तीर्थवेद विद्यालयस्य यः क्रीडकः अस्ति रेखां संस्पर्श्य सः प्रत्यावर्तितः, एकम् अङ्कम् अर्जितवान्। क्रीडकैः इदमेव अवधार्यं यदि अस्माकं समूहस्य अङ्काः वर्धन्तु इति अङ्काय सर्वे क्रीडकाः यत्नयुक्ताः भवन्तु। पुनश्च नारायणानन्द तीर्थवेद विद्यालयस्य अयं क्रीडकः सम्यक् रूपेण क्रीडां क्रीडितवान् भो सः गतः। एकः क्रीडकः निरस्तीकृतः अनेन क्रीडकेन। विश्वविद्यालयस्य अयं क्रीडकः क्रीडायां सन्नद्धः सञ्जातः। सम्यक् रूपेण क्रीडां क्रीडति अयं क्रीडकः, सम्यक् रूपेण क्रीडां क्रीडित्वा प्रत्यावर्तितः। पुनश्च एकवारम् इयं क्रीडा समायोजिता। क्रीडायां सन्नद्धः क्रीडकः पुनः अयं लघुबालकः सम्यक् रूपेण क्रीडां कर्तुं समागतः। स्वकीयां बलं प्रदर्शयति, स्वकीयां बलं प्रदर्श्य निरस्तः सञ्जातः। एकः अवशिष्टः, एक एव क्रीडकः निरस्तः सञ्जातः। स्वामी नारायणानन्द तीर्थवेद विद्यालयतः यः समूहः समागतः अस्ति सः 4 अङ्कानि गृहीत्वा इदानीम् अग्रे प्रचलति। सम्यक् रूपेण क्रीडां करोति, तत्र रेखा स्पर्शनीया भवति। पुनः एकवारं नारायणानन्द तीर्थवेद विद्यालयस्य अयं क्रीडकः सम्यक् रूपेण रेखां संस्पर्श्य स्वकीये समूहे समागतः। उत्साहसम्पन्नैः क्रीडकैः इदानीं कबड्डी ध्वनिक्रीडा क्रीड्यते। तत्र रेखां संस्पर्श्य विश्वविद्यालयपक्षतः यः गतः क्रीडकः अस्ति सः सम्यक् रूपेण क्रीडां विधाय प्रत्यावर्तितः। अस्यां क्रीडायां षड् समूहाः भागं गृहीतवन्तः सन्ति। अत्र सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य आचार्याः, प्रशासनिकाः, कुलसचिवमहोदयाः, अन्येपि आचार्याः, गुरवः तथा च क्रीडायां भागं ग्रहीतुं समागताः क्रीडकाः सम्यक् रूपेण सोत्साहसम्पन्नाः सन्ति। अधुना नारायणानन्द तीर्थविद्यालयस्य समूहः अस्ति सः उत्साहसम्पन्नः, ते सम्यक् रूपेण क्रीडां कुर्वन्ति। अत्र सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य यः समूहः अस्ति तत्र कश्चन इतोपि क्रीडकः निरस्तीकृतः, उभावपि क्रीडकौ केवलम् अत्र अवशिष्टौ स्तः। सम्यक् रूपेण क्रीडां करोति अयं क्रीडकः, तथापि सम्यक् रूपेण क्रीडां क्रीडितवान्, सम्यक् रूपेण गृहीतोपि अङ्कम् अर्जितवान् सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य क्रीडकः।
पुनः सम्पूर्णानंद संस्कृत विश्वविद्यालय से अयं क्रीडकः नारायणानंद तीर्थ विद्यालय समूहे गत्वा स्वकीयां सामर्थ्यं प्रदर्श्य प्रत्यावर्तितः। अंतिम क्रीडा निर्णय रूपेण सम्पूर्णानंद संस्कृत विश्वविद्यालय से कुलसचिव महोदयाः तत्र निर्णयं कुर्वन्ति कः समूहः प्रथमं क्रीडिष्यति प्रथमं प्रहारं करिष्यति इति। पुनः क्रीडा संचालकस्य सीटिका वादनया क्रीडायाः समारम्भो भवति। पुनः वेदनिधि विद्यालय समूहतः यः क्रीडकः अस्ति सः क्रीडां करोति, क्रीडायां प्रदर्शनं करोति, प्रदर्शनं कृत्वा पुनः प्रत्यावर्तितः। वेद विद्यानिधितः यः समूहः समागतः अस्ति ततः एकः क्रीडकः क्रीडायां प्रदर्शनं विदधाति। सम्यक् रूपेण सः क्रीडां कृत्वा संस्पर्श समागतः। अयं क्रीडकः कबड्डी क्रीडायाम् अतीव निपुणः इति मन्ये सर्वं सम्पादयति। अयं क्रीडकः सम्यक् रूपेण परञ्च वेदान्ती वेदविद्यालये यः समूहः अस्ति तत्र क्रीडकाः निरस्ताः सञ्जाताः। सम्पूर्णानंद संस्कृत विश्वविद्यालये या क्रीडा कबड्डी क्रीडा प्रतियोगिता समायोजिता विद्यते अधुना समाप्तिं प्रति गच्छति। समापनावसरे अन्तिमे क्रमे क्रीडकेषु यः उत्साहः अस्माभिः अवलोक्यते सः अतीव सराहनीयः इत्यपि विद्यते। वेदान्ती वेदविद्या प्रतिष्ठानतः यः समूहः समागतः अस्ति सः समूहः मन्ये इदानीम् अग्रे प्रचलति। एकः एव क्रीडकः अवशिष्टः, सर्वेपि क्रीडकाः सम्भूय अयं क्रीडकं ग्रहीतुम् इच्छन्ति। क्रीडकः सम्यक् रूपेण गृहीतः, पुनः न प्रत्यावर्तितुं शक्तः। निर्णये इयं क्रीडा प्राप्ता विद्यते। तत्र वेदनिधि विद्या प्रतिष्ठानतः यः समूहः समागतः अस्ति सोऽपि सन्नद्धः अस्ति। श्वासः यावत् पर्यन्तं तिष्ठति तावदेव क्रीडकः इयं क्रीडां क्रीडितुं शक्नोति। पुनश्च क्रीडकानां मध्ये एकवारं पुनः उत्साहः सञ्जातः। तत्र वेदान्ती वेदविद्यालये समूहे वेदनिधि प्रतिष्ठानतः समागतः क्रीडकः आगत्य स्वकीयं बलं प्रदर्शितवान्। अन्तिमक्रमे इयं क्रीडा विद्यते। पश्यामः कः समूहः विजेता भविष्यति, कः समूहः पराजितो भूतोपि द्वितीयं स्थानं प्राप्स्यति। सर्वैरपि क्रीडकैः सम्यक् रूपेण ध्यानं दत्वा धैर्येण क्रीडा करणीया। सम्यक् रूपेण क्रीडां क्रीडितवान् अयं क्रीडकः इतोपि अङ्कान् अर्जितवान् अस्ति। शोभनं क्रीडकानां मध्ये उत्साहः दृश्यते। अत्र वेदनिधि समूहे क्रीडकानां संख्या अधिका दृश्यते। तथा च अत्र वेदान्ती वेदविद्यालयतः यः समूहः समागतः अस्ति तत्र क्रीडकानां समूहः यः अस्ति तस्मिन् समूहे क्रीडकानां संख्या न्यूना दृश्यते। यतोहि अत्र निरस्ताः सञ्जाताः सन्ति। कबड्डी क्रीडा प्रतियोगिता सम्यक् रूपेण प्रचलति अस्मिन् संस्कृतविश्वविद्यालये। सर्वैरपि एतत् ज्ञानं भवेत् यत् कीदृशी इयं क्रीडा, कथं क्रीडनीया, के च नियमाः स्याः क्रीडाः। सम्यक् रूपेण अयं क्रीडकः एतेन समूहेन गृहीतः। भारतदेशे याः क्रीडाः प्राचीनाः आसन् तेषां प्रचलनं भविष्यत्कालेपि भविष्यति इति कृत्वा इयं क्रीडा भारतसर्वकारेण समायोज्यते। शोभनं विश्वेश्वर वेदभवनम् अथ च स्वामी वेदान्ती वेदविद्यापीठस्य इदानीं समापनचक्रं भविष्यति। इमौ द्वौ गणौ समापनचक्रे प्राप्तवन्तौ स्तः। इदानीं वयं समापनचक्रस्य आनन्दं ग्रहीष्यामः। अन्तिमक्रमे इयं क्रीडा समागता अस्ति। पुनः क्रीडासञ्चालकेन प्रक्षेपणं कृतमस्ति कः समूहः विजेता भविष्यति क्रीडनाय। अतः विश्वेश्वर वेदभवनम् इदानीं क्रीडनाय विजेता सञ्जातः। अतः कः प्रथमं प्रहारं करिष्यति अस्य कृते कः
सहाराय क्रीडायां गमिष्यति। सः निर्णयः कृतः अस्ति विश्वेश्वरवेदभवनं यः समूहः अस्ति सः क्रीडिष्यति। क्रीडकानां मध्ये इदानीम् अन्तिमः निर्णयः प्रचलति। अन्तिमनिर्णये यः समूहः प्रथमं स्थानं प्राप्स्यति तस्य कृते पुरस्कारः निर्धारितः अस्ति। अयं क्रीडकैः सम्यक् रूपेण गृहीतः। पुनश्च एकवारं सञ्चालकमहोदयः चीटिकां वादयति। सञ्चालकमहोदयस्य चीटिकावादनेन क्रीडायाः समारम्भो सञ्जायते। अधुना पक्षपरिवर्तनं भवति। अपरः यः पक्षः अस्ति सः अपरस्मिन् पक्षे गच्छति। उत्साहसम्पन्नेषु क्रीडकेषु एताविधां क्रीडां या क्रीड्यते तत्र महदानन्दस्य विषयः। तयोर्मध्ये सम्यक् रूपेण क्रीडां करोति। अयं विश्वेश्वरवेदभवनतः आगतः क्रीडकः सम्यक् रूपेण गृहीतः। पुनश्च संपूर्णानंद संस्कृत विश्वविद्यालय में कबड्डी का आयोजन में काफ़ी आनंद और उत्साह के साथ हमारे टीम और हमारे गुरुजनों ने काफ़ी अच्छे निर्णय से हम लोगों को खिलाया। इसमें काफ़ी अच्छा आनंद आया। हाँ, गुरुजनों से विनती है कि ऐसे ही और गेम खेलने के लिए और हम लोग को उत्साहवर्धन कराते हैं। ये बहुत ही अच्छा लगा, बहुत अच्छा लगा। ऐसे गेम होते रहने चाहिए। मज़ा आ गया खेलने में। ऐसे गेम हमेशा होते रहें। और ये जो संस्कृत में कबड्डी का संयोजन हुआ बहुत अच्छा लगा। खेलकर बहुत आनंद आया और ऐसे ही बहुत सारे खेल खेलते रहे हम। कबड्डी हमारे देश की एक पारंपरिक खेल है और इसमें बहुत किसी इक्विपमेंट की आवश्यकता नहीं होती है। एक फील्ड चाहिए और उतने प्रतिभागी चाहिए और बढ़िया खेलें और इससे लोग स्वस्थ भी रहते हैं, शारीरिक रूप से बलिष्ठ बनते हैं आगे चलते हैं और देश के लिए बहुत शुभकामनाएं। और अपने हम यहाँ के अपने आचार्यों से भी अनुरोध करेंगे कि ये हमेशा इसको कराते रहें, जिससे कि ये खेल शहरों में भी जीवित बने। ग्रामीण क्षेत्रों में तो वही भी खेलते हैं लोग, क्योंकि शहर क्षेत्रों से करीब ये गायब हो गए हैं। तो ये संपूर्ण संस्कृत विश्वविद्यालय इस क्षेत्र में अग्रणी भूमिका निभा रहा है। तो शहरों में भी कबड्डी प्रतियोगिता अत्र आयोजिता। महान् खेलः अयमासीत्। अत्र सर्वेपि भागं गृहीतवन्तः। षण्णां संस्थानाम् इयं क्रीडा आसीत्। षड्भिः संस्थाभिः सम्यक् भागः गृहीतः। प्रत्येकं गणे अष्टौ छात्राः आसन्। अस्माभिः महान् आनन्दः गृहीतः। एवमेव संस्कृतभाषया भारतीयखेलानां समुत्थानं भवतु। तत्र अस्माकं भारतीयज्ञानपरम्पराकेन्द्रं सम्पूर्णानन्दसंस्कृतविश्वविद्यालयः इतोपि भारतीयखेलानाम् अग्रेपि आयोजनं कुर्यात् इति अस्माकं प्रतीक्षा वर्तते। अस्मिन् खेले अस्माकं विश्वविद्यालयस्य छात्राः, महाविद्यालयीयाः छात्राः, गुरुकुलेभ्यश्च समागताः छात्राः सर्वेपि भागं गृहीतवन्तः। विश्वविद्यालयीयाः अध्यापकाः, कर्मचारिणश्च अस्माकं खेले सहभागिनः अभूवन्। सर्वेपि बहु आनन्दम् अनुभूतवन्तः। कबड्डी क्रीडा खेलनानन्तरं बालकेषु महान् उत्साहः समजनि। इदानीं बालकाः अन्यान् अपि भारतीयखेलान् खेलितुम् उत्साहिताः सन्ति। सर्वेपि अहमहमिकया वयम् अग्रिमपर्याये इमां क्रीडां क्रीडिष्यामः इति भाषमाणाः दृश्यन्ते। अहं मन्ये भारतीयज्ञानपरम्परायाः अयं यः उपक्रमः सः सकारात्मकं प्रतिस्पन्दं प्रददाति। इतोपि वयम् एतस्मिन् पक्षे यतामहे।
क्रीडकाः क्रीडाप्राङ्गणे सन्नद्धाः सन्ति। कबड्डी क्रीडाप्रतियोगिता समारभ्यते। अधुना तु पूर्वाभ्यासः प्रचलति मन्ये। वर्तमानाः क्रीडकाः स्वकीयां सामर्थ्यं प्रदर्शयन्तः क्रीडां कुर्वन्ति। एकेन समूहेन एकः क्रीडकः स्वकीयं बलं प्रदर्शयन्ति। अतीव शोभनं क्रीडति सः क्रीडकः, सम्यक् रूपेण क्रीडित्वा परञ्च बहिर्गतः। सर्वेपि क्रीडकाः सम्यक् रूपेण क्रीडां कुर्वन्ति। भारतीयक्रीडासु अन्यतमा क्रीडा कबड्डी ध्वनिक्रीडा प्रतियोगिता वर्तते। अद्य सम्पूर्णानन्दसंस्कृतविश्वविद्यालये भारतीयज्ञानपरम्पराकेन्द्रस्य उपक्रमरूपेण शिक्षामन्त्रालय प्रेरणया समायोज्यते इयं क्रीडा। अस्यां क्रीडायाम् अत्र बहवः क्रीडकाः प्रतिभागं ग्रहीतुं समागताः सन्ति। शिक्षामन्त्रालयद्वारा प्रवर्तितं प्रसारितं च भारतीयज्ञानपरम्पराकेन्द्रं विद्यते। अस्यां क्रीडायां सर्वेपि क्रीडकाः स्वकीयं बलं प्रदर्शयन्ति। इयं कबड्डी क्रीडा प्रतियोगिता सम्पूर्णानन्दसंस्कृतविश्वविद्यालये समायोज्यते। अत्र आचार्याः आचार्यवृन्दाः स्वकीयं स्थानमलङ्कुर्वाणः सन्ति। अत्र स्थित्वा ते क्रीडायाः आनन्दमनुभवन्ति मन्ये। सम्यक् रूपेण क्रीडा प्रचलति एतेषां निरीक्षणे। सम्पूर्णानन्दसंस्कृतविश्वविद्यालये इयं प्रतियोगिता मन्ये बहुकालानन्तरं समायोज्यते। क्रीडाप्राङ्गणे समूहद्वयं सन्नद्धौ भवतः क्रीडायां स्वकीयं बलं स्वकीयां मेधां प्रदर्शयन्ति क्रीडकाः। एकः क्रीडकः अपरेण क्रीडकेन सम्यक् रूपेण गृहीतः